ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। अस्माभिः यद् गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र परिभाषाप्रकरणे भवामः। अस्य प्रकरणस्य 18 पाठः अस्माभिः गतपाठः पठितः। तस्मिन् 18 पाठे अस्माभिः परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषायाः तत्र कानिचन उदाहरणानि दृष्टानि। तत्र अस्माभिः परिभाषायाः अस्याः अर्थः ज्ञातः यत् परापेक्षया नित्यशास्त्रं, नित्यशास्त्रापेक्षया अन्तरङ्गशास्त्रम्, अन्तरङ्गशास्त्रापेक्षया अपवादशास्त्रम्, एवञ्च परापेक्षया नित्यशास्त्रं, परापेक्षया अन्तरङ्गशास्त्रं, परापेक्षया अपवादशास्त्रम् इत्येवं क्रमेणापि तत्र उत्तरोत्तरं यद् वर्तते शास्त्रं तच्छास्त्रस्य बलीयस्त्वं भवति इति अस्माभिः तत्र दृष्टं। परिभाषायाः अर्थः विचारितः। गतपाठे तावत् विशेषेण परापेक्षया नित्यशास्त्रस्य बलवत्वं भवति इत्यत्र तुदति इति उदाहरणं स्वीकृतं। तत्र पुगन्तलघूपधस्य च इति परशास्त्रं गुणविधायकं तत्प्रबाध्य तुदादिभ्यश्चः इति सूत्रमेव प्रवर्तते। कुतः? तस्य नित्यत्वात्। नित्यत्वं कुतः? यतः गुणे कृतेपि अकृतेपि तस्य प्रवृत्तिः जायते। कृताकृतप्रसङ्गी यो विधिः सः नित्यः इति च अस्माभिः तत्र लक्षणं पठितं नित्यशास्त्रस्य। नाम किं नाम नित्यत्वम् इत्यस्य। ततः यद्यपि अन्यत्र नाम अन्यस्मिन् शास्त्रे नित्यशब्दस्य अर्थः भिद्येत नाम, परन्तु प्रकृते तु नित्यो नाम कृताकृतप्रसङ्गे यः विधिः, नाम सः कस्मिंश्चित् अन्यस्मिन् विधौ कर्तव्ये वा अकर्तव्ये वा निश्चप्रजं प्राप्नोत्येव यदि, तर्हि सः नित्यः भवति इति तत्र अस्माभिः निश्चीयते। अस्तु, अग्रे उच्यते। ततः परम् अस्माभिः नित्यत्वेन तत्र नित्यशास्त्रस्य बलवत्वे बीजं किं भवति इति शेखरग्रन्थस्य पङ्क्तिमादाय सामान्येन तत्र समन्वयनमपि कृतं। सा पङ्क्तिः इत्थमासीत्: अक्लुप्ताभावकस्य नित्यशास्त्रस्य अभावकल्पनापेक्षया क्लुप्ताभावकस्य अनित्यशास्त्रस्य एव तत्कल्पनं युज्यते इति नित्यस्य बलवत्वे बीजम् इति युक्त्या प्रतिपाद्यते। ततः परमस्माभिः परशास्त्रापेक्षया अन्तरङ्गशास्त्रस्य बलीयस्त्वं भवति इति एतस्य उदाहरणं तत्र दृष्टम्। उभये देवमनुष्याः। अत्र परशास्त्रेण प्रथमचरमतयाल्पार्थकतिपयनेमाश्च इत्यनेन उभय इत्यस्य जसि परतः विकल्पेन सर्वनामसंज्ञा प्राप्ता, परन्तु अन्तरङ्गत्वात् सर्वादीनि सर्वनामानि इति सूत्रस्य पूर्वमेव प्रवृत्तौ तत्र नित्यतया एव सर्वनामसंज्ञा भवति उभयशब्दस्य गणपाठे पठनसामर्थ्यात् अथवा पाठसामर्थ्यात्। अतः उभये इति एकमेव रूपं भवति सर्वनामसंज्ञाकारणात् जसः स्थाने शीविधानद्वारा निर्मितं यद्भवति। उभयाः इति तु अनिष्टः प्रयोगः। तत्र एतद्व्याजेन अस्माभिः किं नाम अन्तरङ्गशास्त्रम् इत्यपि तत्र सामान्येन श्रुतं यत् अल्पापेक्षम् अन्तरङ्गं भवति, बह्वपेक्षं बहिरङ्गं भवति। प्रथमचरमतयाल्पार्थिति विभक्तेः अपि अपेक्षां करोति सर्वनामसंज्ञां विधातुं विकल्पेन। अतः बह्वपेक्षं बहिरङ्गं भवति
इति कृत्वा प्रथमचरम इति सूत्रं बहिरङ्गशास्त्रं। सर्वादीनि सर्वनामानि इति तु न तथा। सर्वादीनि सर्वनामानि तु साक्षात् गणपाठे सः शब्दः पठितः यदि गणपाठत्वादेव तस्य शब्दस्य सर्वनामसंज्ञां विधत्ते, तावदेव। अपि च ततः तस्य बलवत्वे बीजं नाम पूर्वापेक्षया परशास्त्रस्य बलवत्वे किं बीजं भवति, नाम किं विनिगमकं प्रमाणम् अथवा कारणम् अथवा युक्तिः का इति सर्वत्र यथा चर्च्यमानं वर्तते तद् अत्रापि चर्च्यते अधुना। अतः एतावान् विषयः अस्माभिः गतपाठे तत्र पठितः। 18 पाठः गतपाठः परिभाषाप्रकरणस्य प्रवृत्तः। तदधुना 19 पाठः अस्य प्रकरणस्य प्रवर्त्स्यति। 19 पाठे अस्मिन् वयं तदेव नाम अन्तरङ्गशास्त्रं यद् वर्तते तत्र बीजं किं भवति, किमपि प्रमाणम् अपेक्षितं भवति अथवा काचित् युक्तिः अपेक्षिता भवति। अतः तत्र उच्यते, बीजम् उच्यते। तस्य बलवत्वे बीजमाह। गतपाठे अन्तिमा पङ्क्तिः का पठिता आसीत् व्याख्यायाः? अल्पापेक्षमन्तरङ्गम् इति हि तल्लक्षणम् इति इत्यतः अग्रे इदानीम् अस्माभिः आरभ्यमाणं वर्तते। तर्हि किमुच्यते? तस्य बलवत्वे बीजमाह इति, नाम तस्य कस्य? तस्य अन्तरङ्गशास्त्रस्य बलवत्वे बीजमुच्यते। किम्? असिद्धं बहिरङ्गमन्तरङ्गे इति मूले पश्यन्तु। परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इत्यतः अनन्तरम् एका अन्या परिभाषा पठिता वर्तते। का? असिद्धं बहिरङ्गमन्तरङ्गे। तस्याः पदविभागः इत्थं भवति। असिद्धं प्रथमान्तं पदं भवति, बहिरङ्गम् इत्यपि प्रथमान्तं भवति, अन्तरङ्गे इति सप्तम्यन्तं पदं भवति। अन्तरङ्गे इत्यत्र विषयसप्तमी वर्तते, निमित्तसप्तमी नास्ति। नाम तस्मिन् इति निर्दिष्टे इति न प्रवर्तते इति। अस्तु, तर्हि न सिद्धम् असिद्धम् एवं खलु। सिद्धासिद्धत्वविचारश्च अस्माभिः पूर्वत्र सिद्धम् इत्यत्र विस्तरेण कृत एव, एवं किल। अतः असिद्धं न सिद्धम् असिद्धं बहिरङ्गं। बहिरङ्गं किं भवति? वयं ज्ञातवन्तः गतपाठे। अन्तरङ्गे इति नाम अन्तरङ्गे शास्त्रे कर्तव्ये इति, अथवा अन्तरङ्गे शास्त्रे प्रसक्ते तत् कथयति अग्रे व्याख्याता। कथयति नाम अस्याः परिभाषायाः अर्थं कथयन्नस्ति व्याख्याता, तत् पश्यन्तु। अन्तरङ्गशास्त्रे प्रसक्ते नाम अन्तरङ्गशास्त्रस्य प्रसक्तौ सत्यां बहिरङ्गशास्त्रम् अविद्यमानं प्रत्येतव्यम् इत्यर्थः। नाम बहिरङ्गशास्त्रं यद् वर्तते तद् नास्ति इत्येव, अविद्यमानम्। असिद्धं नाम किं? नास्ति इत्येव। यथा सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा। असिद्धा इत्यस्य कः अर्थः? नाम सा विद्यमाना नास्ति। कां प्रति? सपादसप्ताध्यायीं प्रति। एवमेव सपादसप्ताध्याय्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति, एवं किल। अतः अत्रापि तत्र तन्नाम असिद्धं वर्तते। किम् असिद्धं वर्तते? बहिरङ्गम् असिद्धं वर्तते। कदा? अन्तरङ्गशास्त्रे प्रसक्ते अथवा अन्तरङ्गशास्त्रे कर्तव्ये, अन्तरङ्गशास्त्रस्य प्रवृत्तौ प्रसक्तौ वा सत्याम्। बहिरङ्गम् असिद्धम्। असिद्धं नाम अविद्यमानं, प्रत्येतव्यं, ज्ञातव्यम् इत्यर्थः, नाम अवगन्तव्यम् इत्यर्थः। समीचीनम्। प्रति उपसर्गपूर्वक इणगतौ इति धातोः तव्यत् प्रत्यये सति तत्र प्रति एतव्यत्, प्रति एतव्य यणसन्धिः प्रत्येतव्य इति तत्र भवति।
नाम अस्य रूपस्य एवं सिद्धिः जायते। तत् प्रत्येतव्यं नाम सामान्येन अवगन्तव्यम् इति अर्थः अस्माभिः बुद्धौ स्थापनीयः। तर्हि अस्याः परिभाषायाः अत्रैव प्रवृत्तिः अस्ति। इदमेव तस्य उदाहरणम् अस्ति। किं यदस्माभिः पूर्वं पठितं किम् उभयेदेव मनुष्याः इत्यत्र तत्र परशास्त्रं बहिरङ्गशास्त्रम् अस्ति। तद् किं प्रथमजन्मतया अल्पार्धकतिपयनेमाश्च कुतः बह्वपेक्षं तद् अतः बहिरङ्गं शास्त्रं तद् कुतः बह्वीः अपेक्षाः करोति अथवा अधिकाम् अपेक्षां करोति, विभक्तेः अपेक्षां करोति कार्यं कर्तुं। सर्वादीनि सर्वनामानि इत्यस्य कृते तु किमपि नापेक्षितं, विभक्तिः नापेक्षिता। मम गणे पाठः अस्ति चेत् पर्याप्तम्, अहं तावता एव सर्वनामसंज्ञां करिष्यामि, नित्यतया च करिष्यामि। प्रथमचर्म इति तु तत्र जस् प्रत्यये परतः एव सर्वनामसंज्ञां विकल्पेन करोति। अतः बहिरङ्गत्वं तस्य वर्तते। एवं किल। अतः अन्तरङ्गशास्त्रे प्रसक्ते नाम सर्वादीनि सर्वनामानि इत्यस्यापि अत्र प्राप्तिः अथवा प्रसक्तिः जाता क्व उभयजस् इत्यत्र। बहिरङ्गं यत् तद् असिद्धं तद् नास्ति एव, तस्य असिद्धता भवति, अतः तद् निवृत्तं भवति इत्यर्थः। नाम अन्तरङ्गस्य एव प्रवृत्तिः भवति इत्यर्थः। एवं किल। ततः अग्रे कथयति इयन्तु परिभाषा वाह ऊढ् इति सूत्रे भाष्ये स्थिता। नाम एषा परिभाषा वाह ऊढ् इति सूत्रे भाष्ये पठिता वर्तते इत्यर्थः। नाम तत्र वाह ऊढ् इत्यत्र ऊढग्रहणेन एषा परिभाषा ज्ञाप्यते। नाम ज्ञापिता एव अस्ति, सूत्रकारेण स्वयमेव एषा परिभाषा ज्ञापिता वर्तते। वाह ऊढ् इत्यत्र ऊढग्रहणेन कथमेषा परिभाषा ज्ञाप्यते इति तु अनुपदमेव अग्रिमेषु प्रकरणेषु स्पष्टीभविष्यति। असिद्धं बहिरङ्गमन्तरङ्गे इत्यस्याः परिभाषायाः एतत्परिभाषासम्बद्धाः अन्येपि विषयाः अग्रिमेषु प्रकरणेषु विस्तरेण स्पष्टीकरिष्यन्ते। समीचीनं। ततः किं कथयति परादपवादो यथा इति। नाम इदानीं परापेक्षया अपवादस्य अस्माभिः सर्वादौ परापेक्षया नित्यशास्त्रस्य उदाहरणं दृष्टं बलवत्वस्य, ततः परापेक्षया अन्तरङ्गशास्त्रस्य बलीयस्त्वस्य उदाहरणं दृष्टं, ततः परम् अधुना परशास्त्रापेक्षया अपवादशास्त्रस्य बलीयस्त्वस्य उदाहरणम् इदानीं दृश्यते। एवं खलु। बलीयसः भावः बलीयस्त्वम् इति यः प्रयोगः मया उच्यमानः वर्तते, सः प्रयोगः कदाचित् बहूनां श्रोतॄणां नूतनः स्यात् यदि, तर्हि बलीयस् इति शब्दात् त्व इति प्रत्ययः, तस्य भावस्त्वतलु इत्यनेन त्वप्रत्यये कृते सति बलीयस्त्वम् इति सिद्ध्यति। सः न अत्रत्यः विषयः, मुखान् निर्गच्छति वारं वारं शास्त्रसंस्कारवशात्, अतः कृत्वा कदाचित् बुद्धौ आयाति यदि, तर्हि तादृशस्य पदस्य किञ्चित् सामान्येन परिचयं कथयन् भवामि। तेन यदि भवतां पूर्वम् अत्र परिचयः अस्ति लाभः, न परिचयः तर्हि भवतामेव शब्दभण्डारः तत्र वृद्धिं यास्यति। भवतु। तर्हि परापेक्षया अपवादस्य बलवत्तायाः उदाहरणं किं कथयति। तत्र कथयन्नस्ति अस्ति दधि इति। अस्ति दधि इति समग्रं सूत्रं कथमस्ति इति चेत् अस्ति दधि सख्यक्षणामनुदात्तः। कथम्? अस्ति दधि सख्यक्षणामनुदात्तः। सप्तमस्य अध्यायस्य प्रथमपादस्य 75तमं सूत्रं भवति। समीचीनम्। अष्टाध्यायी भवतां पुरतः अस्ति यदि तत्र द्रष्टुं शक्यते, अथवा अत्रैव बुद्धौ स्थापनीयम्। ततः कथयति इति परमपि अनेकालिति सर्वादेशं बाधित्वा ङिच्च इति अन्तादेशः तस्य ङिच्च इति अन्तादेशः भवति इति। यद्यपि अस्मिन् विचारे नाम अत्र अस्मिन् विचारे तत्र अस्ति दधि सख्यक्षणामनुदात्तः इति उदाहरणम् इति सूत्रम् अष्टाध्याय्यां कुत्र अस्ति इति महत्त्वं नास्ति। तथा तत् सामान्येन उक्तं मया, नाम सप्तमाध्याये वर्तते।
अत्र तु वयं परापेक्षया क्षन्तव्यः तत्र सत्यं परापेक्षया अपवादशास्त्रस्य बलीयस्त्वं पश्यन्तः स्मः। एषः विचारः अस्माभिः चर्चितः अस्ति पूर्वं। क्व चर्चितः अस्ति इति भवन्तः स्मरेयुः। निच्चा अनेकाल्शित् सर्वस्य इति अनयोः द्वयोः सूत्रयोः तत्र पठनवेलायां खलु अस्माभिः ज्ञातं वर्तते। नाम तत्र ङिच्चा इत्यत्र पठितमासीत् खलु, तत्र सर्वस्य इत्यस्यापवादः इति। नाम अनेकाल्शित् सर्वस्य इत्यस्य अपवादः भवति। गवाग्रम् इत्यादिषु गो इत्यस्य तत्र अवङादेशः उच्यते, स च तस्य सर्वस्य स्थाने प्राप्तः केन अनेकाल्शित् सर्वस्य, परन्तु अस्माभिः अन्त्यस्य एव स्थाने क्रियते। अन्त्यः कः इति चेत् गो इति शब्दे विद्यमानः ओकारः, अतः तत्र यथा तद्वदेव अत्रापि इत्यर्थः। एवं किल। अतः तत्र तादृशमेव साक्षात् तत्र उदाहरणम् अस्माभिः साधनीयं वर्तते। दध्ना, एवं खलु। दधि इति इकारान्तस्य नपुंसकलिङ्गस्य शब्दस्य तृतीयाविभक्तेः एकवचने टा इति प्रत्ययः भवति। तस्य आ इति अवशिष्यते। दधि आ इत्यवस्थायां दधि इत्यत्र यः इकारः, तस्य इकारस्य स्थाने अनङादेशः भवति। केन? अस्ति दधि सख्यक्षणामनोदात्तः। तर्हि तत्र अनङ् इति अनेकाल् वर्तते, अन् इति अवशिष्यते तस्य। तत्र अनेकाल्त्वात् समग्रस्य दधिशब्दस्य स्थाने प्राप्तः सः। कया परिभाषया? अनेकाल्शित् सर्वस्य इत्यनया परिभाषया। परन्तु समग्रस्यापि दधिशब्दस्य स्थाने यदि अयमनङ् स्यात् तर्हि तु दध्ना इति प्रयोगः नैव सेत्स्यति किल, वा न वा? तर्हि तु तत्र अनिष्टमेव लप्स्यते। अतः तत्र ङिच्च इति कथयति, नैव भोः, अत्र समग्रस्य स्थाने अनङ् न भवति, अनङ् ङित् अस्ति, अतः ङित्वात् अयम् अन्त्यस्य स्थाने एव भविष्यति, यथा गवाक्रम् इत्यादिषु अवङ्। तर्हि अन्त्यस्य इकारस्य स्थाने एव भवति। का स्थितिः जायते? दध् अन् टा, दधन् टा, दधन् टा इत्यवस्थायां तत्र दधन् इत्यस्य उपधालोपः भवति, अल्लोपो नः। अकारः गच्छति, किम् अवशिष्यते? दध् न आ मेलनेन दध्ना इति पदं सिद्धं भवति। विशेषेण तु दधिशब्दस्य अन्यानि रूपाणि अस्माभिः शब्दाधिकारप्रकरणे अर्थात् षड्लिङ्गप्रकरणे, शब्दाधिकारप्रकरणम् अर्थात् षड्लिङ्गप्रकरणम् इति, अतः षड्लिङ्गप्रकरणे अग्रे पठिष्यते। इकारान्त अजन्तनपुंसकलिङ्गेषु पठिष्यते। अस्तु, तर्हि पश्यन्तु, अत्र तदेव पङ्क्तेः अर्थः स्पष्टः एव। भवद्भिः एषः विषयः पूर्वं ज्ञातः एव अस्ति, अतः पङ्क्तिं पठन्तु साक्षात्। अस्ति दधि इति अनङ्, नाम अस्ति दधि सख्यक्षणामनुदात्तः इत्यनेन सूत्रेण यः अनङ् विधीयते, इह परमपि अनेकाल् इति सर्वादेशं बाधित्वा, नाम परतः यः अनेकाल् इति सर्वादेशः वर्तते, नाम अनेकाल्शित् सर्वस्य इति परशास्त्रं वर्तते, अस्माभिः दृष्टं खलु। अनेकाल्शित् सर्वस्य इति पञ्चपञ्चाशं सूत्रं भवति, ङिच्च इति त्रिपञ्चाशं सूत्रं भवति, एवं खलु। अतः परतः वर्तते अनेकाल्शित् सर्वस्य इति कृत्वा तस्य एव अत्र प्रवृत्तिः जायते। समीचीनम्। अतः किमुक्तम्? इह परमपि अनेकाल्शित् इति अनेकाल् इति सर्वादेशं बाधित्वा ङिच्च इति अन्त्यादेशः, नाम ङिच्च इत्येव प्रवर्तते। कुतः? अपवादत्वात्। तत्र अपवादत्वं कथं? तद् कथयति, तस्य येन न प्राप्तिन्यायेन तदपवादत्वात्। अपवादलक्षणं पूर्वम् अस्माभिः पठितमेव। येन न प्राप्ते यो विधिरारभ्यते स तस्य अपवादः इति, अपवादत्वात् सः तस्य बाधं कृत्वा एव प्रवर्तते इत्यर्थः। समीचीनम्। अग्रे कथयति, अपवादस्य बलवत्वे बीजं तु अनुपदमेवोक्तं। तत्र बीजं किम् उक्तमासीत् भवन्तः स्मरन्ति?
ऋषिवचनमेव विप्रतिषेधे परं कार्यम् इति। अन्तरङ्गस्य बलवत्वे बीजं किमुक्तं? परिभाषा उक्ता का? असिद्धं बहिरङ्गमन्तरङ्गे। सापि ज्ञापकसिद्धपरिभाषा, नाम वाह ऊठ इति सूत्रे ऊठग्रहणेन ज्ञाप्यते सा परिभाषा। कथं ज्ञाप्यते तत्तु अधुना न उच्यते, अग्रे वक्ष्यते। तत्र गत्वा पुनः अत्र आगत्य स्मर्तव्यम् अस्माभिः भविष्यति वाह ऊठ इत्यादि विचारसन्दर्भे, अथवा यत्रापि विचारः आगमिष्यति तत्र। समीचीनं। नाम किमुक्तवान् अन्तिमायां पङ्क्तौ? अपवादस्य बलवत्वे बीजं तु अनुपदमेव उक्तं, नाम पूर्वम् अनुपदमेव, नाम तत्र पदानुक्रमेणैव उक्तम् इति। तर्हि इति परशास्त्रापेक्षया एकमेकम् उदाहरणं दत्तम् नित्यस्य बलवत्वे, ततः अन्तरङ्गस्य बलवत्वे, ततः अपवादस्य बलवत्वे च इति। इदानीं वयं परापेक्षया कः वर्तते पश्यन्तु, नित्यं वर्तते। नित्यापेक्षया अन्तरङ्गशास्त्रस्य बलवत्वं द्रक्ष्यामः, एवं खलु? तदनन्तरम् अन्तरङ्गशास्त्रापेक्षया अपवादशास्त्रस्य बलवत्वम् द्रक्ष्यामः, एवं खलु? नित्यापेक्षया अपवादः अपि बलीयान् भवति, अन्तरङ्गं तु भवत्येव, अपवादोपि बलीयान् भवति। तद् वयं द्रक्ष्यामः पश्चात्। आदौ नित्यापेक्षया अन्तरङ्गशास्त्रस्य तत्र बलीयत्वस्य उदाहरणं भवति ग्रामिणीकुले इति। अत्र ययोः द्वयोः सूत्रयोः तावत् अपेक्षा भविष्यति। तत्र तयोः सूत्रयोः किञ्चित् सामान्येन स्थानं कुत्र वर्तते अष्टाध्याय्याम् इति द्रष्टव्यम् अस्ति। तत्र इकोच विभक्तौ सप्तमाध्यायस्य प्रथमपादस्य 63सूत्रं वर्तते, 63तमं सूत्रं वर्तते। ततः अग्रे अन्यत् सूत्रमत्र अपेक्षितं, ह्रस्वो नपुंसके प्रातिपदिकस्य, ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रं प्रथमाध्यायस्य द्वितीयपादस्य 47 सूत्रं भवति, एवं खलु? प्रथमाध्यायः द्वितीयः पादः 47 सूत्रं भवति। अष्टाध्याय्यां कुत्र सन्ति इमानि सूत्राणि इति अस्माकं परिचयः स्यात्। प्रयोजनं भवतु अथवा न भवतु, तथापि परिचयः स्यात्। नाम एतत् सूत्रम् अत्र अस्ति, तेन स्पष्टता काचित् भवति, सिद्धान्तः विना भ्रमं बुद्धौ प्रविशति। अस्तु, अधुना आगच्छन्तु वयं कुत्र किं पठन्तः स्मः। नित्यात् अन्तरङ्गं पठन्तः स्मः। नित्यशास्त्रं स्मरन्तु अत्र, अन्यथा अत्रत्यः विचारः स्फुटः न भविष्यति। नित्यशास्त्रं यथा अस्माभिः कृताकृतप्रसङ्गीयो विधिः नित्यः इति यत् पठितं, तुदादिभ्यः शः इत्यस्य पुगन्तलघुपदस्य इत्यपेक्षया नित्यत्वं भवति इति यत् पठितं, तत् सुष्ठुतया बुद्धौ स्थापयन्तु। अतः तत्र नित्यापेक्षया अन्तरङ्गमपि स्मरन्तु, अल्पापेक्षम् अन्तरङ्गम्। अस्तु, प्रकृते नित्यशास्त्रं यद् वर्तते किल, तद् बहिरङ्गमपि भविष्यति इत्यपि पश्चात् ज्ञास्यते, एवं खलु? नित्यमपि अस्ति, परन्तु बहिरङ्गमपि भविष्यति। बहिरङ्गमस्ति अतः कृत्वा एव अन्तरङ्गस्य तत्र प्रवृत्तिः भविष्यति, परन्तु नित्यमपि तद् वर्तते। नित्यं कथं वर्तते तत्तु उदाहरणे स्पष्टी भविष्यति। उदाहरणं द्रक्ष्यामः। उदाहरणमस्ति अस्माकं सविधे ग्रामणिनीकुले इति। तत्र ग्रामं नयतीति ग्रामणी, नाम ग्रामस्य मुख्यः कश्चन भवति इति। नाम ग्रामं न्यायादिपथं
अग्रे नयति इति सः ग्रामणीः भवति पुल्लिङ्गे। कश्चन एकः जनः यः ग्रामस्य प्रधानः भवति, मुख्यः भवति, सः ग्रामणीः इत्युच्यते। एवमेव किमपि कुलं यदि वर्तते ग्रामे, तत् कुलं ग्रामणी भवति। पुल्लिङ्गे कथं रूपाणि? ग्रामणी, ग्रामणीः, ग्रामिण्यौ, ग्रामिण्यः। एवमत्र पुल्लिङ्गे रूपाणि भवन्ति। कथं भवन्ति? तत् ईकारान्त पुल्लिङ्गः शब्दः अत्र कः शब्दः? ईकारान्तपुल्लिङ्गः शब्दः अत्र भवति पुल्लिङ्गे। नपुंसकलिङ्गे अपि ईकारान्तः एव भवति, परन्तु तस्य ह्रस्वः जायते। नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचने किं रूपं? ग्रामणि इति ह्रस्वः जायते। तानि सर्वाणि अपि रहस्यानि शब्दाधिकारे स्फुटानि भविष्यन्ति। अत्र तु सद्यः भवन्तः चिन्तयन्तु, ग्रामणी इत्यस्य शब्दस्य प्रथमाविभक्तेः द्विवचने नपुंसकलिङ्गे ग्रामणिनी इति रूपं भवति। ग्रामणि, ग्रामणि, ग्रामणिनी, ग्रामणीनि एवं रीत्या रूपाणि भवन्ति। द्वितीया ग्रामणि, ग्रामणिनी, ग्रामणीनि एवम् अग्रे अपि रूपाणि भवन्ति, तानि द्रक्ष्यन्ते अग्रे। किं विशेषणं दत्तं? कुले। कुलेति विशेषणम् एतदर्थं दत्तं यद् अस्माकम् उदाहरणस्य सम्यक्तया अवगमनं स्यादिति। नाम ग्रामणिनी इति प्रयोगः अस्माभिः नपुंसकलिङ्गे साधनीयः वर्तते इति। अतः कुलशब्दस्तु भवति एव नपुंसकलिङ्गे, अतः कुलशब्दः अत्र विशेषणत्वेन प्रयुक्तः। समीचीनम्। आम्, तर्हि ग्रामणिनी कुले। अत्र कः शब्दः मूलशब्दः इति उक्तं मया? ग्रामणी इत्युक्तम्। अत्र किं क्रियते इति चेत् आदौ ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण ह्रस्वविधानं क्रियते। अग्रिमां पङ्क्तिं पश्यन्तु किम् उक्तवान्? इह नित्यमपि इकोचिति नुं बाधित्वा ह्रस्वो नपुंसके इति ह्रस्वः प्रथमतः कृते नुमि अनजन्तत्वात् ह्रस्वो न स्यात् इति। अस्तु, पङ्क्तेः समन्वयनं करिष्यते, पङ्क्तिद्वयस्यापि समन्वयनं करिष्यते। आदौ रूपसिद्धिं कुर्मः। ग्रामणी इति शब्दः दीर्घ ईकारान्तः नपुंसकलिङ्गे व्यवह्रियमाणः अस्ति अस्माभिः। नाम अयं दीर्घ ईकारान्तः तत्र पुल्लिङ्गे अपि वर्तते, नपुंसकलिङ्गे अपि वर्तते इत्यर्थः। स्त्रीलिङ्गे अपि वर्तते। अस्तु, तर्हि तत्र ग्रामणी इति शब्दात् प्रथमाविभक्तेः द्विवचने कः प्रत्ययः भवति? औ इति प्रत्ययः। का स्थितिः जाता? ग्रामणी औ इति स्थितिः सम्पन्ना। समीचीनं। ततः ग्रामणी औ इत्यवस्थायां ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण खलु प्रथमाध्यायस्थं यत् सूत्रं वर्तते तेन ह्रस्वः क्रियते। का स्थितिः जायते? नाम तत्र प्रातिपदिकस्य ह्रस्वः इति स्मरन्तु। तर्हि ग्रामणी इति अस्ति, तत्र तु दीर्घः, तत्र प्रातिपदिके तु आ इत्यपि दीर्घः वर्तते, इ इत्यपि दीर्घः वर्तते। कस्य ह्रस्वः कर्तव्यः इति चेत् भवन्तः जानन्ति, षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः स्यात्। बहुद्भिः परिभाषा पठिता वर्तते अलोन्त्यस्य इति। अतः भवन्तः अत्र निर्णेतुं शक्नुवन्ति यत् अत्र कस्य ह्रस्वः कर्तव्यः। अतः ग्रामणी इत्यस्मिन् शब्दे अन्त्यः यः ईकारः तस्य स्थाने ह्रस्वः भवति। तत्सदृशः एव तस्य स्थाने अचश्च इति परिभाषा अपि उपतिष्ठते एव। अचः एव भवति, परन्तु कस्य अचः भवति इति जिज्ञासायां पुनः तत्र अपरा परिभाषा आगत्य उपतिष्ठते, अलोन्त्यस्य इति। समीचीनम्। अतः ग्रामणि कुले क्षन्तव्यः, ग्रामणि औ इति लभ्यते। ततः अत्र
किं क्रियते चेत् एकं सूत्रम् इकोचि विभक्तौ सप्तमाध्यायस्य तृतीयपादस्य तत्र त्रिसप्ततितमं सूत्रं भवति इति मया उक्तमेव। इकोचि विभक्तौ इत्यनेन सूत्रेण नुं क्रियते, नाम तस्य अर्थः कः, कथं तत् प्रवर्तते इति द्रष्टव्यं वर्तते। तस्य अर्थः भवति इगन्तस्य नपुंसकस्य अङ्गस्य अजादौ विभक्तौ नुमागमः भवति इत्यर्थः। अत्र इगन्तम् अङ्गं किं वर्तते, ग्रामणि इति, तस्य अन्ते इक् वर्तते, नपुंसकलिङ्गे च वर्तते। ततः परतः तादृशी विभक्तिः अपि अस्ति, या विभक्तिः अजादिः वर्तते, औ इति अजादित्वं भजते, एवं किल। अतः तस्य औ इत्यस्य स्थाने क्षन्तव्यः, ग्रामणि इत्यस्य कृतह्रस्वस्य नुमागमः भवति। नुमः च न अवशिष्यते, स च मित्। तर्हि कया परिभाषया कुत्र एतेन आगत्य स्थातव्यम् इति जानीमः वयम् इति चेत् मिदचौन्त्यात् परः इत्यनया परिभाषया ग्रामणि इत्यत्र यः विद्यते इकारः, तस्मात् इकारात् परतः आगत्य एषः नुम् आगत्य स्थास्यति। अतः ग्रामणि न औ, एवं खलु, ग्रामणिन् औ इति जातम् अधुना। ग्रामणिन् औ इत्यवस्थायां तदेव औ इत्यस्य स्थाने शी आदेशः भवति नपुंसकलिङ्गे अपि। केन सूत्रेण भवति, कथं भवति, तत्सर्वमपि अस्माभिः तत्र शब्दाधिकारप्रकरणे ज्ञास्यते। औ इत्यस्य स्थाने शी आदेशे सति प्रायः नपुंसकाच्च इति सूत्रमस्ति इति स्मरामि। आम्, तदेव सूत्रं भवति। नपुंसकादङ्गाद् उत्तरस्य औङः शी इत्ययम् आदेशः स्यात् इति तस्य अर्थः। समीचीनं। तर्हि का स्थितिः जायते, ग्रामणिन् ई मेलनेन ग्रामणिनि, नैव, एतावता तु ग्रामनिनि इत्येव जातमस्ति, नकारस्य णकारः तु न कृतः, एवं खलु। ग्रामनिनि इति जातं। ग्रामनिनि इत्यवस्थायां तत्र एकं वार्तिकम् अग्रे पठिष्यते अस्माभिः। अग्रग्रामाभ्यां नयते ऋणो वाच्यः, नाम अग्र अपि च ग्राम इति आभ्यां शब्दाभ्यां परस्य नी धातोः यः नकारः तस्य ण भवति। ग्रामणी इत्यत्र ग्राम उपपदत्वात् नी धातोः कृतप्रत्यये सति ग्रामणी इति शब्दः सिद्धः भवति ईकारान्तः। तत्सर्वमपि अग्रे पठिष्यते। अतः णत्वे सति ग्रामणिनी इति रूपं भवति। समीचीनं। ग्रामणिनी इत्यस्य रूपसिद्धिस्तु कृता, परन्तु अग्रे अधुना किमुच्यते तत् पश्यन्तु। कथयति, इह नित्यमपि इकोचि इति नुं बाधित्वा। अत्र इकोचि विभक्तौ इति किमस्ति, नित्यशास्त्रं वर्तते। कुतः तस्य नित्यशास्त्रत्वम् इति चेत्, कृताकृतप्रसङ्गी यः विधिः सः नित्यः। कथं कृताकृतप्रसङ्गित्वं भवति इति चेत्, ह्रस्वे कृते अपि ह्रस्वे अकृते अपि एषः नुं प्रवर्तते एव। ग्रामणी इत्यस्य ह्रस्वं करोतु तदापि तस्य इगन्तत्वमेव वर्तते, यच्च इगन्तत्वम् इकोचि विभक्तौ इत्यस्य कृते अपेक्षितं। ह्रस्वं न करोतु दीर्घे ईकारे सत्यपि तस्य इगन्तत्वम् अस्ति एव। इकारद्वारा दीर्घस्यापि ग्रहणसामर्थ्यात् तस्य इगन्तत्वम् अस्ति एव। अतः तथापि तत्र नुं भविष्यति एव, एवं खलु। अतः नित्यशास्त्रं किं वर्तते, इकोचि विभक्तौ इत्येव नित्यशास्त्रं वर्तते। परन्तु नित्यत्वादपि तस्य अत्र आदौ प्रवृत्तिः नापेक्षिता। नाम आदौ नाम कस्मात् आदौ, कस्य अपेक्षया आदौ इति चेत् ह्रस्वापेक्षया अस्य पूर्वं प्रवृत्तिः यदि स्यात् तर्हि का स्थितिः भविष्यति, ग्रामणीन् इति शब्दः लप्स्यते। ग्रामणीन् इत्यवस्थायां तु तत्र ग्रामणी इत्यत्र
ईकारस्य ह्रस्वः कर्तुं न शक्यते। कुतः? यतः अत्र तर्हि प्रातिपदिकस्य अन्ते ईकारः नैव लप्स्यते। प्रातिपदिकस्य अन्ते तु कः लप्स्यते? न वर्णः लप्स्यते। यतः आगमाः तु यस्य उक्ताः भवन्ति तस्य अवयवत्वेन एव आगत्य तिष्ठन्ति। समीचीनम्। अतः नुम् इति आगमः यः उक्तः सः आगमः ग्रामणीन् इत्यस्य एव अवयवः इति कृत्वा अयन् अधुना शब्दः अजन्तः न स्थितः। एषः शब्दः अधुना हलन्तः वर्तते। नुमागमानन्तरं हलन्तत्वम् अस्य सम्पद्यते। हलन्तत्वे सति तु ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यस्य प्रवृत्तिः भवितुं नार्हति। कुतः? यथा अलोन्त्यस्य इति परिभाषया अन्ते तत्र ह्रस्वः न लप्स्यते खलु। अन्ते तत्र अलोन्त्यस्य इति परिभाषया अपि च अचश्च इति परिभाषया तत्र अन्त्यः यः वर्तते सः अच् न लप्स्यते खलु, सः तु हल् अस्ति। अतः हलं दृष्ट्वा अनयोः उभयोः अपि निवर्तनं भविष्यति। क्षन्तव्यः, ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यस्य निवर्तनं भविष्यति। तस्य तत्र प्रवृत्तिः एव भवितुं नार्हति। अतः तत्र स्यात् नाम नित्यशास्त्रं किम् इकोचि विभक्तौ इति, तथापि नित्यत्वादपि तस्य प्रवृत्तिः न भवति। कुतः? नित्यत्वात् अन्तरङ्गस्य बलीयस्त्वात् इति। पूर्वपरनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति नियमद्वारा। अतः अन्तरङ्गस्य एव अत्र प्रवृत्तिः भवति। अन्तरङ्गञ्च प्रकृते किम् इति चेत् ह्रस्वो नपुंसके प्रातिपदिकस्य इति अस्ति अन्तरङ्गं। कुतः? तदिदानीं परिशीलनीयं। नाम इकोचि नाम तदेव अल्पापेक्षम् अन्तरङ्गं बह्वपेक्षं बहिरङ्गम् इति यदस्माभिः उक्तं तन्नियमं पुरस्कृत्य अधुना अत्र अस्माभिः परिशीलनीयं वर्तते यत् कस्य अन्तरङ्गत्वं वर्तते कस्य च बहिरङ्गत्वं वर्तते इति। अतः तत्र पश्यन्तु, ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यस्य अर्थः कः वर्तते? सः कथयति अथवा तत्सूत्रं कथयति, नपुंसकलिङ्गे प्रातिपदिकं यदि अस्ति तर्हि तस्य ह्रस्वं करोमि, तावदेव, अन्यत् किमपि नास्ति। आम्, अत्र आगत्य अस्य ह्रस्वं करोतु इति तु अन्याः परिभाषाः आगत्य कथयन्ति, तद् अस्य कार्यं नास्ति। ताः परिभाषाः एतं गृहीत्वा तत्र नयन्ति। भोः तत्र अचश्च कथयति, भोः अचः नाम कस्यचित् स्वरस्य स्थाने एव त्वया ह्रस्वः कर्तव्यः। अलोन्त्यस्य कथयति, भोः त्वया अन्त्यस्य वर्णस्य स्थाने ह्रस्वः कर्तव्यः। परन्तु अचः स्थाने मया ह्रस्वः कर्तव्यः, अथवा मम कृते तत्र स्वरः अपेक्षितः कश्चन, तस्यैव मया ह्रस्वः कर्तव्यः, अथवा मम कृते तत्र अन्त्यः एव अपेक्षितः, तस्य मया ह्रस्वः कर्तव्यः इति न कथयति। इति तु तस्य कार्यमेव नास्ति। तस्य तु एकमेव कार्यमस्ति, किं? ह्रस्वं करिष्यामि, तावदेव। तत्र मह्यं तु नपुंसके विद्यमानं प्रातिपदिकमस्ति चेत् पर्याप्तं, तस्य ह्रस्वं करिष्यामि। क्व कर्तव्यम् इति मम PA जनाः आगत्य, नाम मम सहायकाः आगत्य वदिष्यन्ति, मां स्वयमेव नेष्यन्ति, आगच्छतु अस्य ह्रस्वं करोतु, स्वरस्य ह्रस्वं करोतु, तत्रापि अन्ते विद्यमानस्य स्वरस्य ह्रस्वं करोतु इति। अतः अस्य तु निमित्तं किमपि नास्ति। अस्मै नपुंसकलिङ्गे विद्यमानं केवलं प्रातिपदिकमपेक्षितं, तावदेव। इदानीम् आगच्छन्तु इकोचि विभक्तौ, तत्रापि परिशीलयामः। तस्य अपेक्षाः किम्? अस्य ह्रस्वोनुपुंसके प्रातिपदिकस्य इति सूत्रापेक्षया अधिकाः वर्तन्ते वा अथवा न्यूनाः तस्य अपेक्षाः वर्तन्ते इति चेत् कथं तस्य सूत्रार्थः पठितः अस्माभिः इति चेत् इगन्तस्य अङ्गस्य नुमागमः भवति अचिविभक्तौ इति। अस्य तु बह्व्यः अपेक्षाः वर्तन्ते। इगन्तम् अङ्गम् अपेक्षितम् इति एकं, समीचीनं। परतः विभक्तिः अपेक्षिता इति द्वितीयम्, इति द्वितीया अपेक्षा। विभक्तिः अपि कीदृशी अपेक्षिता? अजादिः विभक्तिः अपेक्षिता इति एतावत्यः अस्य अपेक्षा वर्तते। अतः बहिरङ्गम् इदं भवति। अतः बहिरङ्गमपि अस्ति, नित्यमपि अस्ति। नित्यं कुतः वर्तते? नाम एतस्य प्रवृत्तिः भविष्यत्येव, अस्य प्रवृत्तिः न भविष्यति इति नास्ति। नुमागमं विना ग्रामणीनी कुले इति प्रयोगः नैव सेत्स्यति।
भविष्यति, अतः एव नित्यतां भजते सः। परन्तु नित्यतायां सत्याम् अपि सः बहिरङ्गः, तस्य बहिरङ्गत्वमपि वर्तते। अतः नित्यस्य अस्य बहिरङ्गत्वात् तत्र नाम अन्तरङ्गशास्त्रं यद् वर्तते ह्रस्वोन्पुंसके प्रातिपदिकस्य, तस्य एव अत्र पूर्वं प्रवृत्तिः भवति। परन्तु अत्र अन्तरङ्गशास्त्रं, तर्हि अत्र भवतां बुद्धौ शङ्का स्यात्, तर्हि बहिरङ्गस्य एव इदम् उदाहरणं जातं खलु, नाम बहिरङ्गापेक्षया अन्तरङ्गस्य बलीयस्त्वं भवति इत्येव अत्र वक्तव्यं। नित्यापेक्षया बहिरङ्गस्य बलीयस्त्वं भवति इति कुतः नोच्यते इचेत् सर्वात्मना तथा न वक्तुं शक्यते। कुतः? बहिरङ्गस्य तु निवृत्तिः एव खलु भवति, तस्य तु प्रवृत्तिः एव न भवति। अतः नित्यशास्त्रम् अपि अस्ति तद् किम् इकोचि विभक्तौ इति, नाम कृते ह्रस्वे अथवा अकृते ह्रस्वे उभयथापि इकोचि विभक्तौ इत्यस्य प्रवृत्तिः जायते एव, वा न वा? अतः तत्र नित्यशास्त्रत्वादेव, नाम तस्य यद्यपि नित्यशास्त्रत्वात् प्रवृत्तिः भवति, परन्तु पूर्वम् उभयोः मध्ये कस्य प्रवृत्तिः भवति इति चेत् अन्तरङ्गशास्त्रस्य एव प्रवृत्तिः भवति। अन्तरङ्गशास्त्रं तु अस्माभिः अधुना दृष्टमेव, अल्पापेक्षाः सन्ति इति कारणात् ह्रस्वोन्पुंसके प्रातिपदिकस्य इत्यस्य एव अन्तरङ्गशास्त्रत्वं भवति। इकोचि विभक्तौ इति तु बहिरङ्गशास्त्रत्वं भजते इति कृत्वा, परन्तु नित्यशास्त्रमपि भवति इति कृत्वा तस्य पूर्वं प्रवृत्तिः न भवति, अतः तस्य पश्चात् प्रवृत्तिः भवति। समीचीनम्। अतः तत्र आदौ ह्रस्वः भवति, यतः अचम् अन्ते पश्यति, कः? ह्रस्वोन्पुंसके प्रातिपदिकस्य, अतः तस्य ह्रस्वं करोति, तदनन्तरम् इकोचि विभक्तौ इत्यनेन नुम् भवितुम् अर्हति, नास्ति समस्या। अतः ग्रामणिनी कुले इति प्रयोगः सिद्ध्यति। तदेव उक्तमग्रे किं प्रथमतः कृते नुमि, नाम अत्र प्रथमतः यदि नुम् क्रियते तर्हि अनजन्तत्वात्, तर्हि तस्य अजन्तत्वं न लभ्यते, अनजन्तत्वं लभ्यते, नाम हलन्तत्वं लभ्यते इत्यर्थः। ह्रस्वो न स्यात्, नाम ह्रस्व एव न स्यात्, कुतः? अन्ते स्वराभावात् इति। तर्हि इदमुदाहरणं वर्तते नित्यशास्त्रापेक्षया अन्तरङ्गशास्त्रस्य बलीयस्त्वस्य। समीचीनम्। इदानीम् अग्रे अत्र उदाहरणं यद्यपि दातव्यमासीत्, किं? नित्यशास्त्रापेक्षया अपवादशास्त्रस्य बलीयस्त्वं भवति, तदुदाहरणम् अस्ति वा न वा इति अग्रे गच्छता कालेन स्पष्टीभविष्यति। सद्यः अत्र न दत्तं, तर्हि न भवति इति बुद्धौ स्थापयन्तु। न भवति भवति न भवति इति सद्यः वयं न द्रक्ष्यामः, अग्रे यत्र आगमिष्यति, नाम एतन् नित्यशास्त्रमस्ति, अतः एतस्य अयमपवादः, एतेन अपवादत्वात् तस्य बाधः कृतः इति सर्वं वयं यदि तादृशम् उदाहरणम् अग्रे आगमिष्यति तर्हि अग्रे द्रक्ष्यामः। सद्यः वयम् अत्र इदानीम् अन्तरङ्गशास्त्रापेक्षया अपवादशास्त्रस्य उदाहरणं द्रक्ष्यामः। समीचीनम्। वस्तुतः नित्यशास्त्रस्य अपवादशास्त्रम् अथवा नित्यशास्त्रं प्रबाद्य अपवादशास्त्रस्य उदाहरणं स्याद् वा इति मम सन्देहः। कुतः? यतः अपवादस्तु सर्वात्मना प्रबाध्य एव तिष्ठति, सः तु बाधमेव करोति उत्सर्गशास्त्रस्य। नित्यशास्त्रस्य नित्यत्वं यदि तर्हि तु तेन प्रवर्तनीयमेव, तस्य प्रवृत्तिः जाता, तर्हि अपवादस्य किं प्रयोजनम् इति मम भाति। अतः एव अत्र नित्यापेक्षया अपवादस्य उदाहरणं न दत्तं। तथापि गच्छता कालेन अग्रे द्रक्ष्यामः, यदि आगमिष्यति तत्र पुनः चिन्तनम् अत्र आगत्य करिष्यामः। भवतु। सद्यः तु वयम् अग्रे अन्तरङ्गशास्त्रापेक्षया अपवादशास्त्रस्य बलीयस्त्वस्य उदाहरणं द्रक्ष्यामः। एवं तर्हि अपवादशास्त्रापेक्षया कथयति व्याख्याता, किं कथयति? अन्तरङ्गादपवादो यथा, नाम अन्तरङ्गशास्त्रापेक्षयापि अपवादशास्त्रस्य इदमुदाहरणं भवति इत्यर्थः। किमुदाहरणोच्यते? दैत्यारिः श्रीशः। अन्तरङ्गशास्त्रं किं भवति वयं जानीमः। अल्पापेक्षम् अन्तरङ्गम्,
अपवादशास्त्रं किं भवति तदपि वयं जानीमः। येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादः इत्यपि जानीमः। उदाहरणमस्ति दैत्यारिः शीशः इति। तत्र कानिचन सूत्राणि सन्ति, तेषां सूत्राणां क्रमः बुद्धौ स्थापनीयः। नाम तानि तानि सूत्राणि क्व क्व वर्तन्ते इत्यर्थः। समीचीनं। तत्र एकं तु आदुगुणः इति सूत्रं षष्ठाध्यायस्य प्रथमपादस्य 87तमं सूत्रं भवति। समीचीनं। ततश्च इको यणचि इति सूत्रं द्रष्टव्यं। षष्ठाध्यायस्य प्रथमपादस्य 77तमं सूत्रं भवति। समीचीनं। ततः अकस्सवर्णे दीर्घः इत्यस्य सूत्रस्यापि तत्र अष्टाध्याय्यां स्थानं कुत्र वर्तते तदस्माभिः आदौ एव स्पष्टीकर्तव्यं। तत् षष्ठाध्यायस्य प्रथमपादस्य 1,100तमं सूत्रं भवति। भवतु पश्यामः। उदाहरणद्वयं दत्तं। कस्य अन्तरङ्गशास्त्रापेक्षयापि अपवादशास्त्रस्य बलवत्ता भवति इत्यत्र उदाहरणं दत्तं। किं? दैत्यारिः शीशः। आदौ अनयोः रूपसिद्धिं कुर्मः। तत्र दैत्यारिः इत्यत्र दैत्यानाम् अरिः एवं विग्रहे दैत्य अरि अनयोः द्वयोः शब्दयोः वयं जानीमः अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण दैत्य इत्यत्र यकारोत्तरवर्ती यः अकारः, अरिः इत्यत्र यः आद्यः अकारः, अनयोः द्वयोः अकारयोः दीर्घः आकारः आ इति जायते। एवं मानव। अतः दैत्यारि सुसस्य ऋत्विसर्गस्य दैत्यारिः इति रूपं सिद्ध्यति इत्यर्थः। एवञ्च शीशः इति उदाहरणं। शीशः इत्यत्र पूर्वपदं शी, उत्तरपदम् ईशः इति अथवा ईश इति। तत्र अत्रापि अकस्सवर्णे दीर्घः। अकस्सवर्णे दीर्घः इत्यस्य कः अर्थः? अकः सवर्णे अचिपरे पूर्वपरयोः दीर्घ एकादेशः भवति। नाम पूर्वपदस्य अन्ते अकवर्णः कश्चन अपेक्षितः। नाम अकप्रत्याहारस्थः कश्चन वर्णः अपेक्षितः। ततः परः तस्य एव कश्चन सवर्णी स्यात्। तुल्यास्य प्रयत्नं सवर्णम्। अतः सः परतः विद्यमानः यः सवर्णी यदि कोऽपि अस्ति तर्हि पूर्वपरयोः स्थाने दीर्घ एकादेशः भवति इत्यर्थः। शी इत्यत्र दीर्घः ईकारः अस्ति, अकप्रत्याहारे अन्तर्भवति। ईशः इत्यत्रापि दीर्घः ईकारः वर्तते, तस्य सवर्णी च सः वर्तते। कस्य? ईकारस्य। अतः दीर्घो भवति। दीर्घः यद्यपि उभावपि दीर्घौ स्तः, परन्तु सवर्णदीर्घत्वेन दीर्घः ईकार एव अत्र आयाति। अतः शीशः इति रूपं सिद्धं भवति। दैत्यारिः इत्यत्रापि एवमेव। दैत्य इत्यत्र विद्यमानः अकारः, तस्मात् परतः तस्य सवर्णी अकारः वर्तते, अतः दीर्घो भवति इति। एवं खलु। उदाहरणानि साधितानि। इदानीम् अन्तरङ्गापेक्षया अपवादस्य बलीयस्त्वस्य इदमुदाहरणद्वयं कथं भवति तदत्र उच्यते। कथयति? परमपि सवर्णदीर्घं बाधित्वा अन्तरङ्गत्वात् आदुगुणे आदुगुणे यणि च प्राप्ते अपवादत्वात् सवर्णदीर्घः एव अत्र भवति। नाम परं शास्त्रं वस्तुतः किं भवति? सवर्णदीर्घविधायकं भवति। कयोः अपेक्षया भवति? दैत्यारिः तत् इत्यत्र आदुगुणः इति सूत्रं प्रबाध्य आदुगुणः इत्यस्मात् परत्वं भवति तस्य। शीशः इत्यत्र इको यणचि इत्यस्मात् परत्वं तस्य भवति। वयमादौ एकं स्वीकृत्य पश्यामः। पश्यन्तु। दैत्यारिः इत्यत्रैव चिन्तनं करिष्यामः। तदनन्तरं सर्वस्याः अपि पङ्क्तेः समन्वयनं करिष्यामः। दैत्य अरिः इत्यत्र सवर्णदीर्घः येन क्रियते तद् अस्ति 61101 षष्ठाध्यायस्य प्रथमपादस्य तत्र 100,100तमं सूत्रम्। एवं किल?
अतः तत्र किं भवति चेत् सवर्णदीर्घः भवति। अस्तु, इदानीम् अत्र प्राप्तिः कस्य अस्ति तत् चिन्तनीयमस्ति। आदुगुणः, तस्य कः अर्थः? अवर्णात् अचिपरे पूर्वपरयोः गुण एकादेशः स्यात्। गुणः इत्याख्यः एकादेशः भवति इति उच्यते। तर्हि अत्र आदुगुणः इत्यस्य कृते यद्यदपेक्षितं तत्तत् सर्वमस्ति एव खलु। क्व? दैत्य अरिः वा न वा? दैत्य अत्र अन्ते अकारः अस्ति एव खलु। अतः अस्मात् आत् अर्थात् अस्मात् अकारात् गुणे परतः गुण आद्गुणः नैव अचिपरतः, तत्र इको एणचित्यतः अचि इति अनुवर्तते। अचिपरतः, परतः अच् अस्ति एव खलु। कः? अ इत्येव, अरि इत्यस्य अ इत्येव। अतः उभयोः स्थाने अपि गुणः भवेत्। गुणः यदि भवेत् तर्हि द्वयोः अपि अकारयोः तत्र स्थानेन्तरतमः इति परिभाषां पुरस्कृत्य अ इत्येव स्यात्। तर्हि तु दैत्यारिः इति रूपं सिद्ध्येत वा? न खलु। दैत्यरिः इति अनिष्टः प्रयोगः सिद्धः स्यात्। तन्मा भूत् इति एतदर्थं तत्र उच्यते। किमुच्यते? यत् अन्तरङ्गादपि अपवादः बलीयान् भवति। अत्र आदगुणः इति अन्तरङ्गशास्त्रम्, अकस्सवर्णे दीर्घः इति तु बहिरङ्गशास्त्रं। कथं? यत् आदगुणः इत्यस्य अल्पापेक्षत्वम् अपि च अकस्सवर्णदीर्घः इत्यस्य बह्वपेक्षत्वं वर्तते, अतः अन्तरङ्गत्वात् सः प्रवर्तते। परन्तु अपवादः वर्तते अकस्सवर्णदीर्घः इति कृत्वा सः प्रबाध्य तिष्ठति। अस्तु, अन्तरङ्गत्वं कथं वर्तते आदगुणः इत्यस्य? किं कथयति सः? अवर्णात् अचिपरतः एकादेशं करोति सः, तावदेव। तस्य कृते पूर्वपदस्य अन्ते अकारः अपेक्षितः, परतः कश्चन अच् अपेक्षितः। समीचीनम्। अकः सवर्णदीर्घः इति किं कथयति? अकः सवर्णदीर्घः कथयति अकः अचिपरे, परन्तु कीदृशे अचिपरे? सवर्णे अचिपरे इति कथयति। एवं खलु। नाम सामान्यः अच् नापेक्षितः, सवर्णसंज्ञकः अच् एव अपेक्षितः इति तस्य काचित् अधिका अपेक्षा वर्तते। अतः अकः सवर्णदीर्घः इति बहिरङ्गत्वं भजते, आदगुणः इति अन्तरङ्गत्वं भजते। तथापि आदगुणः इति असिद्धं बहिरङ्गमन्तरङ्गे इति न्यायं पुरस्कृत्य न प्रवर्तते। नाम तस्य बलवत्वम् अत्र अन्तरङ्गत्वादपि न भवति। कुतः? अपवादस्य एव परमबलीयस्त्वं भवति। यद्यपि क्वचित् अपवादाः अपि हन्यन्ते, अर्थात् अपवादान् प्रबाध्यपि प्रवर्तन्ते शास्त्राणि, तानि तु विरलानि एव स्थलानि अग्रे ज्ञास्यन्ते। सद्यः तु भवन्तः एतदेव चिन्तयन्तु, अपवादशास्त्रं परमबलीयस्त्वं भजते। अतः अत्र कथं तस्य अपवादत्वं भवति इति चेत् अन्तरङ्गत्वात् आदुगुणः इति प्राप्ते सत्यपि येन न प्राप्ते यो विधिरारभ्यते, नाम आदुगुणः इति सूत्रस्य अवश्यं प्राप्ते सति यः विधिः आरभ्यते, कः विधिः आरभ्यते? अकः सवर्णे दीर्घः इति विधिः आरभ्यते, स तस्य अपवादः, नाम सः तस्य बाधकः भवति इत्यर्थः। अतः अत्र अकस्सवर्णे दीर्घः इति अन्तरङ्गम् अपि आदुगुणः इति शास्त्रं प्रबाध्य प्रवर्तते इत्यर्थः। अतः किं रूपं सिद्ध्यति इति चेत् तत्र दैत्यारिः इति आ इति दीर्घवर्णयुक्तः एव प्रयोगः अत्र सिद्धः भवति इत्यर्थः। समीचीनम्। एवमेव अत्रापि पश्यन्तु। क्व? श्री ईशः। अत्र आदुगुणस्तु न प्राप्नोति, परन्तु अन्तरङ्गम् इको एणचि इति प्राप्नोति। किं कथयति पश्यन्तु। इकः स्थाने एण स्यात् अचिपरतः। अस्यापि निमित्तद्वयमेव, इक अपेक्षितः पूर्वपदस्य अन्ते, परतः अच् अपेक्षितः, तावदेव। अतः श्री इत्यत्र दीर्घः ईकारः इक् प्रत्याहारे अन्तर्भवत्येव खलु। तस्य ग्रहणशास्त्रात् ग्रहणत्वात् परतः ईश इत्यस्य अच् अस्ति एव, अतः इकः स्थाने यण् भवेत् खलु। यण् यदि जातः तर्हि किं रूपं स्यात्? श्रीशः। श्रीशः नाम यकारस्यापि श्रवणं मध्ये स्यात्, स तु नापेक्षितः।
अतः अत्र इको यणचि इति न प्रवर्तेत तदर्थमुच्यते नाम अन्तरङ्गत्वादपि अपवादस्य बलीयस्त्वं भवति। इको यणचि यद्यपि पूर्वशास्त्रमेव परन्तु अन्तरङ्गशास्त्रं वर्तते कस्यापेक्षया अकस्सवर्णे दीर्घः इत्यस्यापेक्षया। तत् कुतः यतः तत्तु किं कथयति इगन्तम् अङ्गमपेक्षितं परतः अच् अपेक्षितः तावदेव। अकस्सवर्णे दीर्घस्तु किं कथयति अगन्तम् अङ्गमपेक्षितं ततः परे सवर्णः अच् अपेक्षितः, नाम अन्ते अक् अपेक्षितः तस्मात् परः सवर्णः अच् अपेक्षितः। सामान्यः अच् न सवर्णः, तत्सवर्णः एव सः भवतु इति, एवं खलु। अतः एवं तस्य बहिरङ्गत्वात् अत्र यद्यपि असिद्धं बहिरङ्गमन्तरङ्गे अथवा अन्तरङ्गापेक्षया नाम बहिरङ्गापेक्षया अन्तरङ्गस्य बलीयस्त्वं भवति इति यद्यपि उच्यते तथापि यदि सः अपवादः तर्हि अन्तरङ्गशास्त्रस्यापि तत्र बलीयस्त्वं न भवति, एवं खलु। अतः इको यणचि इति इको यणचि इत्यस्य अत्र अवश्यं प्राप्तौ सत्यां क्व शीशः इत्यत्र अवश्यं प्राप्तौ सत्यां तत्र पुनरपि यः विधिः आरभ्यते येन न प्राप्ते यो विधिः आरभ्यते सः तस्य अपवादः इति न्यायेन इको यणचि इत्यनेन अवश्यम् अत्र प्राप्तौ सत्यां तत्र अकस्सवर्णे दीर्घः इति यदारब्धं भवति सः तस्य अपवादः भवति, एवं खलु। नाम इको यणचि इति अन्तरङ्गम् अपि प्रबाध्य तिष्ठति। अतः अत्र यण न भवति अपि तु दीर्घ एव भवति। अतः अत्र नाम तत्र शीशः इत्येव प्रयोगः भवति इत्यर्थः। इदानीम् अग्रिमां पङ्क्तिं पश्यन्तु, सा पङ्क्तिः भवतां स्फुटा भविष्यति। किं कथयति पश्यन्तु। परमपि सवर्णदीर्घं बाधित्वा, अष्टाध्याय्याम् अस्माभिः दृष्टमेव, अतः एव मया पूर्वं सूत्राणां सङ्ख्या उक्ता आसीत् वा न वा। नाम परमपि सवर्णदीर्घं बाधित्वा, आदुगुणः इत्यस्मादपि परतः वर्तते सवर्णदीर्घविधायकं शास्त्रम्, इको यणचि इत्यस्मादपि परतः वर्तते सवर्णदीर्घं विधायकं शास्त्रम्। अतः किं कथयति परमपि सवर्णदीर्घं बाधित्वा अन्तरङ्गत्वात् आदुगुणे यणि च प्राप्ते अन्तरङ्गत्वात् नाम सः सवर्णदीर्घशास्त्रं बहिरङ्गं वर्तते, अतः आदुगुणे यणि च प्राप्ते अपवादत्वात् सवर्णदीर्घः भवतु। नाम अन्तरङ्गत्वं तत्र अनयोः कयोः आदुगुणः अपि च इको यणचि इत्यनयोः, तथापि तत्र अपवादश्चेत् तर्हि परत्वात् अकस्सवर्णे दीर्घः इत्येव प्रवर्तते। एवमेव अग्रेपि अस्माभिः सर्वत्र अवधानं कृत्वा एव प्रवर्तनीयं। नाम क्व किं शास्त्रम् अन्तरङ्गत्वं भजते किञ्च बहिरङ्गत्वं भजते किञ्च कस्य च तत्र प्रवृत्तिः भविष्यति, अस्माकं हस्ते कः नियमः वर्तते इति सर्वमपि मनसि आकलय्य अस्माभिः प्रवर्तनीयं स्यात्, एवं खलु। इति एतावता तत्र परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषास्थः विचारः समाप्तः भवति। जागरूकतया एकैकोऽपि विचारः अत्र अस्माभिः बुद्धौ स्थापनीयः। सर्वोऽपि विचारः युगपत् तिष्ठेत इति नास्ति आवश्यकं, परन्तु अवगन्तव्यः तु अवश्यम्। अवगतश्चेत् सः बुद्धौ स्थितः इत्येव अर्थः। यतः विचारे अवगते पुनः सकृत् अवलोकनेन तत् पुनः विस्मृतं चेदपि स्मृतिपथम् आयाति यदि, तर्हि शास्त्रे कार्यं प्रचलति। नाम अपेक्षितं यद् भवति तत् अपेक्षिता गतिः या भवति सा अपेक्षिता गतिः लभ्यते एव। पश्चात् तु अस्माकम् अनुभवद्वारा अपि तस्याः गतेः सम्प्राप्तिः जायते एव। अतः एवं रीत्या तत्र एतत् परिभाषागतः विचारः भवति। अद्य तावत् वयम् एतावदेव द्रक्ष्यामः। अन्तिमा परिभाषा अग्रिमे पाठे पठिष्यते। अकृतव्यूहाः पाणिनीयाः इति परिभाषा भवति। तां परिभाषाम् अग्रिमे पाठे वयं पठिष्यामः। अद्य अहं चिन्तयामि यावत् एषः पाठः
उपान्तिमः पाठः परिभाषाप्रकरणस्य समाप्तिं गतः। अग्रिमः पाठः अन्तिमः स्यात् इति अहं भावयामि। अतः एषः 19 पाठः परिभाषाप्रकरणस्य अत्र समाप्तिं सम्पन्नतां गतः। मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।